ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि करिष्यामि सिद्धिर्भवतु मे सदा। सिद्धिर्भवतु मे सदा सिद्धिर्भवतु मे सदा। सिद्धिर्भवतु मे सदा। अद्य कारक विभक्तीनां विभक्ति प्रत्ययानाम् अथवा विभक्ति अर्थानाम् अभ्यासं कृत्वा तासां सर्वासां विभक्तीनाम् उपयोगः कथं भविष्यति तस्य कृते एवं चिन्तितः पर्यायः यत् वयं रघुवंशस्य प्रथमसर्गस्य किञ्चित् अध्ययनं कुर्मः। यथा क्रमेण श्लोकं पश्यामः तत्र तत्र के व्याकरणस्य नियमाः तत्र स्थापिताः सन्ति अथवा तत्र कानि सूत्राणि वयं ज्ञातुम् अवगन्तुं शक्नुमः तस्य विचारः करिष्यते। रघुवंशस्य लेखकः कः इति चेत् सर्वप्रसिद्धं कालिदासः, कविकुलगुरु कालिदासः। कालिदासस्य जीवनचरित्र विषयं यदि पश्यामः तस्य विषये एवं कथा वर्तते यत् कालिदासः तस्य बाल्यावस्थायाम् अथवा तारुण्य अवस्थायां तावत् विद्वान् नासीत् इति किं वदन्ति वर्तते। नाम विद्वांसः तथा वदन्ति, सः मूर्खः आसीत् इति वदन्ति। तस्य एव कथा एवं वर्तते यत् एकवारं सः वृक्षस्य उपरि आरुह्य वृक्षम् आरुह्य तस्य वृक्षस्य शाखायाः उपरि उपविश्य तामेव शाखां कर्तयति स्म। नाम पश्यन्तु कियान् सः मूर्खः आसीत् इति वदन्ति। तस्मिन्नेव राज्ये यत्र कालिदासः वसति स्म कथा एवं वर्तते, तत्र एका विदुषी राजकन्या आसीत्। तस्याः समीपे तस्याः पुरतः न कोऽपि विद्वान् तत्र वसति स्म। नाम यः कोऽपि आगच्छति स्म सा तां पराजयति स्म। तावती विदुषी आसीत्, किन्तु सा विदुषी ज्ञानेन सह तत्र विनम्रता नाम्नः गुणः भवेत्, किन्तु सा राजकन्या अहङ्कारी आसीत्। इति कृत्वा अन्ये ये पराजिताः विद्वांसः आसन् तैः एवं चिन्तितं यत् येषाम् अहङ्कारी वर्तते खलु, यद्यपि विदुषी किन्तु अहङ्कारी, इति कृत्वा किं कुर्मः, अस्याः विवाहः केनचित् मूर्खेण सह कारयामः इति तेषां चिन्तनम् अभूत्। इति कृत्वा सा राजकन्या विद्यावती तस्याः नाम, कालिदासस्य पत्नी भवति सा अग्रे गत्वा। अन्येषां विदुषाम् एवं चिन्तनं कालिदासस्य विवाहः अनया सह कुर्मः इति, तथा ते कुर्वन्ति अपि। अनन्तरं विवाहात् परम् एकस्मिन् दिने प्रसादात् प्रेक्ष्यति इति वाक्यम् अस्माभिः पठितं खलु। प्रसादम् आरुह्य कालिदासः तथा विद्यावती राजकन्या एकत्रिताः आसन्। तदा पृष्ठतः नाम अधः उष्ट्राणां समूहः तत्र आगतः इति कथा अस्ति। तदा राजकन्या कालिदासं पृच्छति, भोः किम् एतत्? तदा सः कालिदासः उष्ट्रः एवं न वदति, सः वदति उट्रः। तेन शब्देन एव सा राजकन्या अवगच्छति यत् अयं मूर्खः न किमपि जानाति इति। तदा
प्रासादस्य उपरि उभावपि तत्र आसन् खलु इति कृत्वा सा राजकन्या कालिदासम् अधक्षिपति इति कथा वर्तते। अधक्षिपति, कालिदासः पतति, सः पतति, किन्तु कुत्र पतति? काली देवी वर्तते खलु, महाकाली, तस्याः मन्दिरे एव पतति। हम तत्र पतति, तत्र जनाः अथवा कालिका माता तत्र प्रसन्ना भवति इति वदन्ति। सा वदति किम् अभूत्, कस्मात् एवं प्रकारः? तदा कालिदासः एवं वदति, विद्या। कालिका देवी तथास्तु इति वदति। नाम किम, बेचारा कालिदास वहां जाकर के गिरा और उस पतन क्रिया से कालिका माँ प्रसन्न हो गई और कालिका माता ने बोला कि क्या क्या चाहिए आपको? तो बेचारा को ऐसे सुनाई दिया, किसने आपको यहाँ नीचे तक पहुंचाया, किसने धक्का दिया? तो वो विद्या का नाम बताता है, विद्या नाम विद्यावती। लेकिन कालिका माता को ऐसा लगता है कि ये विद्या चाहता है, तो उन्होंने आशीर्वाद दे दिया, तथास्तु विद्यावान भविष्यति इति। ततः एवं ये अपि एकः प्रकारः वदन्ति। अपरः सः काली देव्याः उपासनां करोति इति अपि अयम् एकः प्रकारः वर्तते। यदा सः विद्यावान् भवति तदा पुनः गृहं प्रति गच्छति। अधुना यदा गृहं प्रति गच्छति तदा सः द्वारं वादयति, टक्टकायते तेन। तदा तस्य पत्नी जानाति कालिदासः पुनः आगतः इति। तदा सः वदति, अस्ति कश्चित् वाग्विशेषः? जो आप दरवाजा बजा रहे हो, आपके पास कुछ वाणी बिणी है कि नहीं, कुछ बोलने लायक है कि नहीं? सा किं पृष्टवती? अस्ति कश्चित् वाग्विशेषः। कालिदासः अधुना मूर्खः नासीत्, सः तु विद्वान् अभूत् खलु इति कृत्वा सः वदति, अस्ति इति पदं स्वीकृत्य तेन स्वतन्त्रम् एकं काव्यं रचितं। जानन्ति वा किमस्ति तत्? अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः पूर्वापरो वारिनिधिवगाह्य स्थितः पृथिव्याम् इव मानदण्डः। अस्ति इति पदं स्वीकृत्य तेन कुमारसम्भवः इति नाम्ना एकं काव्यं रचितं। कुमारसम्भवं भवन्तः जानन्ति एव, कुमारस्य जन्म इति। अस्ति शब्दः अभूत् कश्चित् इति द्वितीयः। तं शब्दं स्वीकृत्य कालिदासेन अपरं काव्यं रचितं। किं तत्? कश्चित् कान्ता विरहगुरुणा स्वाधिकारात् प्रमत्तः इति मेघदूतस्य प्रथमः एव श्लोकः अयम्। कश्चित् कान्ता विरहगुरुणा, कश्चन पुरुषः कान्ता विरह गुरुणा, गुरुणा नाम महत्, महत् विरह गुरुणा, विरह गुरुणा, तस्य कृते तस्य जीवने महत् तत्र विरह अभूत्। कस्य? कान्तायाः विरह। सः किम् आसीत् इत्यादिकं भवन्तः जानन्ति एव। कश्चित् यक्षः स्वाधिकारात् प्रमत्तः, तस्य स्वामी कुबेरः तं शपति यद् भवान् पृथ्वीलोके गत्वा तत्र एकवर्षं यावत् स्वस्य जीवनं यापयतु इति। तत् द्वितीयं काव्यप्रकारं कालिदासस्य कुमारसम्भवम् एकं, द्वितीयमस्ति मेघदूतम्। अधुना तृतीयः शब्दः कः इति चेत् अस्ति कश्चित् वाग्, वाक् इति शब्दः अथवा वाग् इति प्रयुक्तः। तं वाक् शब्दं स्वीकृत्य कालिदासेन तृतीयं महाकाव्यं रचितं। किमस्ति तत्? वयं यद् अधीमहे रघुवंशं, तस्य प्रथमः एव श्लोकः अस्ति, वागर्थाविव सम्पृक्तौ वागर्थः प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। अस्य श्लोकस्य सम्यक्तया अध्ययनं वयं कुर्मः। ततः
किञ्चित् कालिदासस्य एवं इमानि काव्यानि वर्तन्ते। विशेषः इति शब्देन अभिज्ञानशाकुन्तलं, ऋतुसंहारम् इत्यादिकं सर्वं स्वीकृतं, मालविकाग्निमित्रम् एवं स्वीकर्तुं शक्यन्ते। अस्ति अनेन कुमारसम्भवः, कश्चित् इत्यनेन मेघदूतं। वाग्विशेषः, वाक् इति शब्देन रघुवंशं, विशेष इति पदेन मालविकाग्निमित्रं तथा ऋतुसंहारम् एवं सर्वं संगृह्यते। अनेन एव बृहत् कार्यं तेन कृतम् इति कृत्वा तत्र एवं वदन्ति यत् पुरा कवीनां गणना प्रसङ्गे, तत्र कवीनां गणनां कुर्मः, कति कवयः सन्ति, के विद्वांसः, के श्रेष्ठाः इति गणनां कुर्मः इति चिन्तनम् आसीत्। दे try to count who is best among all kavis. Then they, now while doing ganana, counting, we just count like this. Kalidasah, first name came, Kalidasa. And who is Sreshta after Kalidasa? That how they try to find. Pura kavinam ganana prasange kanishthika adhishthita Kalidasah. Kalidasah kanishthita adhishthita. Okay. Kalidasa were put into first place. Then thereafter, कवीनाम गणना प्रसंगे कनिष्ठिकाधिष्ठित काली अद्यापि तत्तुल्य कवेः अभावात्, अद्यापि तत्तादृशः कालिदास सदृशः कवेः अभावात् अनामिका सार्थवती बभूव। अस्याः अंगुल्याः नाम किम् इति चेत् अनामिका। तस्याः अनामिका इति अस्ति। कस्मात् इति वदति कनिष्ठिका अधिष्ठित कालिदासः अनामिका सार्थवती बभूव। दूसरा कोई उनको मिला ही नहीं, इसलिए इसका जो नाम है ना अनामिका, वो सार्थ हो गया, ऐसा तात्पर्य है। तो ये हो गया कालिदास का ब्रीफ इंट्रोडक्शन जिन्होंने रघुवंश की निर्मित की। अभी रघुवंश के बारे में थोड़ा सा आपको पहले श्लोक के ऊपर आता हूँ। और भी बहुत सारे उपमा अलंकार के बारे में वगैरह बताना था, लेकिन मुझे नहीं लगता समय परमिट करेगा, तो डायरेक्टली हम टेक्स्ट के ऊपर आते हैं, है ना। रघुवंशम, आर यू एबल टू सी रघुवंश? Yes. वी आर गोइंग टू सी। प्रथम सर्गस्य विशेषतः अध्ययनं करिष्यते। अयं श्लोकः मया स्थापितः। अस्ति कश्चित् वाग्विशेषः एवं प्रश्नः आसीत्। तस्य प्रश्नस्य आधारेण एव कालिदासेन तस्य काव्यानि रचितानि। एका कथा सा अपि मया उक्ता एव। ततः कनिष्ठिका अधिष्ठित कालिदासा अद्यापि तत्तुल्य कवेरभावात् अनामिका सार्थवती बभूव। तस्य श्लोकस्य अर्थः प्रतिपादितः। अधुना अद्य किं किं पठिष्यते? प्रस्तावना तु पूर्वमेव कृता एव। अधुना मंगलाचरणम् अद्य अधिष्यते। ततः उपोद्घातः नाम कवि स्वमतिं कथं प्रतिपादयति, स्वं प्रति निरहंकारत्वं कथं प्रदर्शयति, कथम् अहं मूढः अस्य रघुवंशस्य प्रतिपादने तत् प्रतिपादति। बहु समीचीनाः श्लोकाः तत्र वर्तन्ते। पश्यन्तु, अधुना अग्रे सरामि। प्रथमः श्लोकः अस्ति। वागर्थाविव सम्पृक्तौ वागर्थः प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। बहु चिन्तितः अयं श्लोकः बहुभिः विद्वद्भिः। अधुना ये व्याकरणं पठितवन्तः, संधि प्रकरणं भवतु उत समास प्रकरणं भवतु उत कारक प्रकरणं भवतु, तस्य अत्र उपयोगः कर्तव्यः। कथं? प्रथमः शब्दः अस्ति वागर्थौ इव। वागर्थौ इव अत्र का संधि स्यात् भवन्तः जानीयुः। संधि प्रकारं जानन्ति वा? औ
वर्तते। औ अनन्तरम् इकारः औ अस्ति। गुणसन्धि न गुणसत्र न भविष्यति। गुणार्थं तु अकार आकारः स्यात् परोऽस्मिन् पदे खलु। औ ए ऐ This is स Ayadish. सन्धिप्रकारः। अयादि अयादि आदेशः भवति। वागर्थौ औ आसीत् तस्य स्थाने आौ इति आदेशः भविष्यति। तेन वागर्थाविव सम्पृक्तौ वागर्थः प्रतिपत्तये अन्यत् तु सरलं वर्तते। अधुना यदा भवन्तः श्लोकं पश्यन्ति तदा सर्वप्रथमं किं कुर्मः? क्रियापदं यद् वर्तते तन् अन्विष्यामहे। किमस्ति क्रियापदम्? Vande. वन्दे। वन्दे इति आत्मनेपदिनः प्रत्ययः। लट्लकारस्य एकवचनं वर्तते। अहं वन्दे। यदा श्लोके कर्ता न दीयते कविभिः अथवा शास्त्रकारैः तदा किं क्रियापदं दृष्ट्वा वयं कर्तारं तत्र स्थापयामः। कः कर्ता? अहं वन्दे। अहं नाम अत्र वयमपि स्वीकर्तुं शक्यमे। अहं वन्दे अथवा कालिदासः वन्दे। कान् वन्दे अथवा कौ वन्दे अथवा किं वन्दे? Pitarau. मुख्य विशेष्यपदं किं वर्तते? सम्पृक्तौ न न पश्यन्तु, सम्यक्तया अवगच्छन्तु। अहं वन्दे। अहं वन्दे वागर्थाविव Parvati Parameshwara. मुख्य विशेष्यपदं वर्तते पार्वती परमेश्वरौ। कीदृशौ पार्वती परमेश्वरौ इति प्रश्नश्चेत् जगतः पितरौ। ते कथं सन्ति? वागर्थाविव सम्पृक्तौ। नाम वाक् वाणी, अर्थः मीनिंग। यदा यदा शब्दः उच्यते तदा तदा तस्य सकाशे अर्थः अपि भवति। नाम ते सर्वदा सम्पृक्तौ भवतः। वाक्च अर्थश्च सर्वदा एव एकत्रितौ भवतः, एकत्रितं भवन्ति इत्यर्थः। संलग्नौ भवतः। Can you say that in English? I didn't understand Vagartha Viva Speech Samprukta. and meaning, they always live together. Whenever you say any word, there would be some meaning of that word, right? So vak and artha, they stay together. They never separated. Samprukto means sallagno. They are together, always together. Similarly, Iva means similarly, Parvati and Parameshwaro. See, I have put this picture appropriately. They are not separated. Even Bhagwan Shiva and Parvati, they are always together. How? Like अर्धनारीश्वर क्षम्यताम् अर्धनारीश्वर पश्यन्तु, तत्र वाक् रूपेण विद्यमाना पार्वती वर्तते, अर्थरूपेण विद्यमानः भगवान् शिवः वर्तते। ते सर्वदा एकत्रिताः भवन्ति इति तात्पर्यम्। अधुना पश्यन्तु, विशेष्यपदमस्ति पार्वती परमेश्वरौ। ते किं? तस्य विशेषणं किं? तयोः विशेषणमस्ति जगतः पितरौ। फर्स्ट विशेषणं, दे आर mother, father or parents of whole world. They are creators, they are sustainers. That is the meaning. And how they are? They are always together. Like what? Like vak and artha. Okay, but why you are bowing down them? That would be the another question. So what is the purpose of bowing down? Find out the purpose. To show purpose, what case we use? Many cases we use, but here which case is being used? एक वर्ड हमने अभी तक डिफाइन नहीं किया, वही उत्तर आएगा उसका।
आ वाक् अर्थ प्रतिपत्तये प्रतिपद्यते to get the clear understanding of words as well as meaning. मम बुद्धौ नाम यदा यदा काव्यं रचनीयं तदा वाक् नाम स्पीच वाण्याः अपि आवश्यकता भवति, नाम शब्दानाम् आवश्यकता भवति। तद् तेन सह अर्थस्य अपि सम्यक् प्रतिपत्तिः भवेत्। तस्य कृते नाम प्रतिपत्तये वाक् तथा अर्थस्य प्रतिपत्तये किम् अहं जगतः पितरौ पार्वती परमेश्वरौ वन्दे। अयं तात्पर्य। इदं स्पष्टं। नाउ इंटरेस्टिंगली Sorry, Awesome. I didn't understand. okay Vag pratipattaye. हाँ so I am bowing down Parvati and Parameshwaro, who are the parents of world, which are like Vak and Artha, always together, like Vak and Artha always to stay together. Similarly, Parvati and Parameshwar are never separated. And why I am bowing down? To get clear understanding of words as well as meaning, to get sphuranam in my mind of all words which are going to be used in my काव्यम। तो जब भी मैं काव्य रचना करूंगा, अच्छे अच्छे शब्द मेरे दिमाग में आए, मेरे बुद्धि में अच्छे अच्छे शब्दों का स्फुरन हो, जिनके अच्छे अच्छे अर्थ हो, तो वो एप्रोप्रिएट वर्ड मेरे हाथ के द्वारा वहां लिखे जाए। उसकी प्रतिपत्ति के लिए, उसकी प्राप्ति के लिए मैं क्या कर रहा हूं? उनको प्रणाम कर रहा हूं। इतना अर्थ, ठीक है, और क्लियर हो जाएगा। अभी इंटरेस्टिंगली पार्वती परमेश्वरो कालिदासः कौ द्वौ वदति इति चेत् पार्वती परमेश्वर। अभी पहला वाला अर्थ हमने कर दिया, क्या? कालिदास पार्वती को तथा परमेश्वर मतलब भगवान शिव जी को नमस्कार कर रहा है। इतना क्लियर है। तस्य कृते समासः पार्वती च परमेश्वरश्च इति कर्म समासः द्वन्द्व समासः कृतः। पार्वती परमेश्वरौ इति समाहार द्वन्द्वः कृतः, तेन अर्थः लब्धः। इतोपि अर्थद्वयं कर्तुं शक्यं। किं भवति? पितरौ इति एकं पदमस्ति। तस्य पितरौ इति पदस्य उभयता समास विग्रह कर्तुं शक्यं। कथं? माता च पिता च पितरौ इति समस्त पदम भवति। माता च पिता च पितरौ। अभी माता भी और पिता भी उनका एक समस्त पद करते हैं ना, पितरौ ऐसा अवशिष्ट रहता है। ठीक है, उस समास के आधार पे हमने क्या कर दिया? पार्वती परमेश्वरो। वहां माता कौन है? पार्वती है। परमेश्वर कौन है? तो भगवान शिव जी है। लेकिन कोई कोई व्याख्यानकार ऐसे भी बोलते हैं पितरौ अनेन पिता च पितरौ इत्यपि वक्तुं शक्यं है ना। पिता च पितरौ मतलब दो पिता। अभी इस श्लोक में दो पिता कैसे है, ये दिखाना है हमें। तो कैसे दिखा सकते हैं? तो बोलते हैं, अभी देखो समास विग्रह कैसे करते हो, उसके ऊपर बहुत सारे अर्थ आएंगे। 3 अर्थ बताऊंगा मैं आज आपको इसके, ठीक है। अभी इसका अन्वय आपको पता ही है, एक बार यहाँ नाउ मेरा जी इट वुड बी हेल्पफुल फॉर यू। वाक् अर्थौ इव संपृक्तौ जगतः पितरौ पार्वती परमेश्वरौ वागर्थ प्रतिपत्तये वंदे। दैट इज द अन्वय। English meaning you can read whenever you get time. Let me move to समास विग्रह। पश्यन्तु, अयं श्लोकः एवं वर्तते। अधुना प्रथमः विग्रह एवं अस्माभिः कृतः पार्वती च परमेश्वरश्च इति। पार्वती परमेश्वरौ एकशेषः अपि कर्तुं शक्यते। माता च पिता च पितरौ। द्वितीयः समस्तपदं समासः एवं विहितः। पार्वती पह। पह मीन्स व्हाट? पाति इति पह।
पार्वतीं पाति इति पार्वतीप नाम किम? भगवान शिव। जो पार्वती का रक्षण करता है उनको बोलेंगे पार्वतीप, मतलब भगवान शिव। इतना क्लियर? Avinash, for some reason today, there is a breakup in your Oh, voice. It keeps breaking up. Is it, others are also feeling that? Yes, little bit. oh, acha. Let me keep It is my. understandable. Okay. Now, first Samas Vigraha we have done. Parvati Parameshwar, we have got the meaning Parvati and Parameshwar. These are two parents, right? Then some commentators say there are Pitacha Pitacha, there are two fathers. Who are they? Bhagavan Shiva and Bhagavan Vishnu. How you are getting that meaning? Little bit Samasta Vigraha, Samaspada Vigraha we have to do like this. Parvati Pa and Rameshwarau means what? Parvati Pah Nama Bhagavan Shiva and Ramayaha Ishwarah Rameshwarah Namakah Rama Nama Lakshmi इति कृत्वा Lakshmi. विष्णुः इति अर्थः तत्र अवगन्तुं शक्यः है कि नहीं? पार्वतीपः इससे हम लेंगे भगवान शिव और रमेश्वरः इससे हम लेंगे भगवान विष्णु। वो भी अर्थ सही है ना? तो पिताच पिताच ऐसे भी समास करते हैं, ऐसे दो पिताजी हम ले सकते हैं। अभी तीसरा मीनिंग क्या हो सकता है? और तीसरा मीनिंग बता रहा हूं मैं। पार्वती परः तथा मेश्वरः मेश्वरः पार्वती परः पार्वती एव परा यस्य कृते सह कः भगवान शिव। फिर से वही अर्थ आ रहा है, भगवान शिव और भगवान विष्णु। लेकिन ये दो अर्थ कैसे आ रहे हैं? समास विग्रह देखो कितना चेंज किया उन्होंने। एक पद में कहा गया हाइलाइटर, यहां देखो, यहां विग्रह करते समय पार्वतीप यहां रुक गए तो भी अर्थ आ रहा है। रमेश्वर यहां रुक, दूसरे पद यहां से शुरुआत की तो भी अर्थ आ रहा है। यहां देखो पार्वती परह, ऐसा जब विग्रह कर देंगे पार्वती परह ऐसा भी एक अर्थ आ रहा है। मेश्वरः मे नाम मा इति शब्दं जानन्ति। मा इत्युक्ते लक्ष्मी। तत्र अमरकोशे एवं एकः श्लोकः वर्तते, लक्ष्मी पद्मा लया पद्मा कमला श्रीहरिप्रिया इंदिरा लोकमाता मा क्षीराब्दितनया रमा। मा इत्यस्य अर्थः कः? लक्ष्मी। ओके, सो मा प्लस ईश्वर किं भविष्यति? मेश्वर। मायाः ईश्वरः, रमायाः ईश्वरः, लक्ष्म्याः ईश्वरः कः? भगवान विष्णु। विष्णु। हाँ, तो पार्वती परमेश्वरौ अनेन कथनेन वयं किं स्वीकर्तुं शक्नुमः? फर्स्ट पेयर इज पार्वती एंड भगवान शिव, एंड सेकेंड पेयर वुड बी भगवान शिव and Bhagwan Vishnu. How you are deriving that meaning? There are two ways. First way is Parvati Pah Rameshwaro. That is one way. Second way, Parvati Parah Me Ishwarah. Meshwarah. Kshamyata. Meshwarah. Mayaha Ishwarah. Mayayaha Ishwarah. Atva Ramayaha Ishwarah. That is. So now all three meanings are clear. If there is any doubt, please ask. Otherwise, we will move to next topic. Okay, वाक् श्रूयते अर्थश्च अवगम्यते। तत् किमर्थम् इमाः उपमाः तत्र दीयन्ते? उच्यते वाक् इति शब्देन, वाक् इति स्त्रीलिङ्ग शब्दः। तथैव वाक् शब्दस्य स्थाने का भवति? पार्वती भवति। अर्थः इति पुल्लिङ्गः शब्दः। अर्थ इति शब्देन किं स्वीकर्तुं शक्नुमः? भगवान शिवः। यथा वाक् च अर्थश्च सर्वदा एकत्रितौ भवतः, तथैव
पार्वती च परमेश्वरश्च सर्वदैव एकत्रितौ भवतः इत्यर्थः। इतोपि बृहत् विचारः परिवर्तते। what is ekatritau mean? Together. एकत्रितो मतलब Because एक साथ। three like always I think of it as a three. So ekatritau always I will think as something, एकत्रित means three. Together actually. Ekatra means what? Together. Ekatra. Okay. Okay. प्रथमः श्लोकः मङ्गलाचरणं समाप्तं। मङ्गलाचरणस्यापि प्रकाराः भवन्तः जानन्ति एव इति कृत्वा तत् न वदामि अधुना। आशीर्वादनमस्काररूपमङ्गलम् एण्ड् वस्तुनिर्देशरूपमङ्गलम् अत्र नमस्काररूपमङ्गलं वन्दे इति शब्देन ज्ञातुं शक्यम्। अस्तु, इतोपि बृहत् विचारः वर्तते, किन्तु एवमेव गच्छामश्चेत् एकस्मिन् कक्षायाम् एकः एव श्लोकः भविष्यति। अधुना सम्प्रति कविकुलगुरु कालिदासः स्व अहंकारं परिहरति। अधुना सः किं वदति? रघुवंशस्य वर्णनकरणार्थं मम अल्पमति न समर्था। अहम् अल्पज्ञः अस्मि, अल्पशक्तिमान् अस्मि, कथं तस्य रघुवंशस्य वर्णनं कर्तुं पारयामि? तस्य विषये किञ्चित् वदति। अयमेव विदुषां नम्रता भवति। तत्र ज्ञानेश्वर महाराजस्य वाङ्मयं यदि पश्यन्ति, सः योगी अपि आसीत्, सः ज्ञानी अपि, उपजताचित् ज्ञानी एवं वदन्ति। किन्तु यदा सः ज्ञानेश्वरी इति ग्रन्थस्य लेखनं करोति तदा सः वदति, तस्य एषा पंक्ति प्रसिद्धा, जरी बालक बोबडा बोली का वाकडा वेचुका पाऊली ते गोड करुणी माऊली रिझे जेवी कश्चन बालकः भवति। बाल्यकाले सः वक्तुं कथं वदामि इति न जानाति, किन्तु किमपि किमपि वदति। पप्पा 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 इति वक्तुं न अर्हति, पापा इत्यादिकं किमपि किमपि वदति। अम्बायाः नाम अपि सः वक्तुं न पारयति, किन्तु यत् किञ्चित् किमपि वदति तस्य विषये माता सर्वदा आनन्दम् एव अनुभवति। भवति न वा? कथं भोजनं कुर्मः बालकः न जानाति, किन्तु सः पितायाः समीपे पितुः समीपे उपविश्य सः पितरम् एव भोजयति। ज्ञानेश्वर महाराज तथैव वदति यत् ओ भगवान् निवृत्तिदासः नाम क्षम्यतां निवृत्तिराजः तस्य ज्येष्ठभ्राता ज्ञानेश्वर महाराजस्य, किन्तु सर्वदैव गुरुरूपेण तत्र आसीत्। भगवान् ज्ञानेश्वरः निवृत्तिनाथं गुरुः मन्यते स्म। अधुना सः गुरोः सकाशात् उपविश्य, गुरोः पुरतः उपविश्य ज्ञानेश्वरीं लिखन् अस्ति। तदा सः वदति, प्रभु तुम्ही महेशाची या मूर्ति, यू आर भगवान शिव, मी दुबळा अर्चितसे भक्ती, आई एम दुर्बल, आई एम वेरी वीक, I am not able to make clear in front of you whatever I am writing. I am just trying it with your grace and blessings. That's how he says. Actually, he is a jnani, but still he gets that vinamrata. Similarly, here Kalidasa has done same prakar. He says, Vasurya prabhavo vamshaha vachalpa vishaya matihi तितिर्षुर्दुस्तरं मोहात् उडुपेनास्मि सागरम्। अधुना अन्वयार्थं पश्यन्तु। क्व सूर्यप्रभवो वंशः, सूर्यप्रभवः वंशः, सूर्यवंशः, रघुवंशः। सूर्यात् प्रभवः तस्य। क्व सूर्यप्रभो, कहाँ है वो सूर्यवंश और कहाँ मेरी अल्प विषयमति। So he is like comparing, अरे यार वो
सूर्यवंश कहा है, जिसकी कीर्ति इतनी महान है, जिसका वर्णन मुझे करना है वो तो महान है, और मेरी जो बुद्धि उसका विवरण करने वाली है वो विषय, वो मति कैसी है? अल्प विषया मति, डजंट नो मच, अल्प विषया मति है, it is limited intellect. Then still I am trying to write something about Raghuvamsha, how I am titirshuhu sagaram titirshuhu. Now if someone tries to cross ocean by what? Udupena. Udupa means this small kind of nauka, boat, बहुत छोटी से, जिसमें एक या दो लोग बैठ सकते बस। ऐसे नौका से यदि कोई समुद्र पार करना चाहता है, देखो कर सकता है क्या? सावरकर जी ने किया है रत्नागिरी, लेकिन उन्होंने सागर नहीं पार किया, थोड़ा सा प्रदेश। देखो तो कालिदास जी बोल रहे हैं, नाउ आई हैव टेकन अ वर्क which is like Surya Prabhava Vamsha. I have to describe Surya Vamsha, but to describe that I am Alpadnya, I cannot. If I am trying this, it is going to be like what? If somebody is taking a boat, a small boat, to cross the ocean, how that ocean is dustaram sagaram, dukkhena tartum यह वर्तते सह दुस्तरः तम दुस्तरम सागरम तितिर्षुः अहम कथम कीदृशः भवामि? मोहात् उडुपेन तितिर्षुवत् भवामि। अभी हिंदी में थोड़ा बताता हूँ। तितिर्षुः मतलब तरने की इच्छा करने वाला, किसको? दुस्तरम सागरम तितिर्षुः, दुस्तर जो सागर है उसको तरने की। कैसे? उडुपेन, ये छोटे से बोट से। वो जितना डिफिकल्ट होने वाला है ना, मेरे लिए भी उतना ही डिफिकल्ट होने वाला है ना? तो लेकिन आई हैव टेकन दिस वर्ड, हाउ? मोहात, आउट ऑफ डिल्यूजन, ऐसा अर्थ करना होगा क्या यहाँ? मोह इस शब्द का अर्थ हम कैसे करेंगे यहाँ? प्रीति बहुत है मेरे उसमें, उस कार्य में, इस प्रकार का अर्थ करना होगा। ठीक है, इसलिए मैंने एक कार्य लिया है और मैं पूरा भी करूंगा।